व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्ननघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति अमुक्पटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यमिति आमुक्पटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। अन्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः चलति। साम्प्रतं तत्र अनुदात्तं पदमेकवर्ज्यम् इति परिभाषासूत्रस्य व्याख्यानं जायमानं विद्यते। पूर्वदिने आगमस्य विकारस्य प्रकृतेः प्रत्ययस्य च पृथक् स्वर निवृत्त्यर्थम् एकवर्जं पदस्वरः इति श्लोकवार्तिकम् उक्तमासीत्, यत्र आगमस्य चत्वारः अनड्वाः इति प्रयोगौ दत्तौ वर्तेते। विकारस्य अस्थना दधना इति तत्र अस्ति तर्हि सत्यक्षणामनुदातः इति सूत्रेण अनङ् आदेशः भवति। प्रकृतिस्वरस्य विषये यथा गोपाय इत्यत्र गोपाय घटकः यः यकारस्य अकारः सः धातुः सूत्रेण उदात्तः भवति। प्रत्यय इति विषये प्रत्यय इति शब्देन प्रत्ययः इति सूत्रमेव वर्तते। प्रत्ययः द्विदात्तः भवन्ति इति कृत्वा अत्र तव्य प्रत्ययान्तः कर्तव्यम् इति प्रयोगः तैत्तरीय इति प्रयोगः अत्र दत्तः आसीत्। एतेषां पदे युगपत् स्वरः प्राप्नोति इष्यते च एक एव स्वरः स्यात्, तच्च तत्र यत्नं विना न भवितुमर्हति इति कृत्वा अनुदात्तं पदमेकवर्जम् एतत् सूत्रं कथितमस्ति इति। अनुदात्तं पदमेकवर्जम् इति सूत्रस्य प्रयोजनम् अत्र प्रतिपादितं वर्तते। भाष्यकारः कथयति यानि प्रयोजनानि एतत् सूत्रस्य भवता दत्तानि सन्ति तानि प्रयोजनत्वेन स्वीकर्तुं शक्यते। कथमिति? यौगपद्यं तवै सिद्धम्। अत्र कारणमस्ति, एकं सूत्रं वर्तते तवै चान्तश्च युगपत्। एतत् सूत्रम् अत्र तवै चान्तस्य युगपत् इति सूत्रेणैव अत्र सिद्धे। यौगपद्ये अत्र यौगपद्यं शास्ति यत् तद्ज्ञाप्यति आचार्यः सर्वत्र युगपत् स्वरः न भवति इति कृत्वा अत्र तवै चान्तस्य युगपत् इति सूत्रम् अत्र कृतं वर्तते। अत्र विषये तवै चान्तस्य युगपत् इति प्रतीकमादाय कैयटः कथयति अनेन गतेः पूर्वस्य पदस्य प्रकृतिस्वरः विधीयते। अनेन अर्थात् अनेन सूत्रेण गतेः पूर्वस्य गतिसंज्ञकः यः शब्दः वर्तते तस्मात् पूर्वः यः वर्तते तस्य प्रकृतिस्वरः भवति तवै चान्तस्य युगपत् इत्यनेन तवै प्रत्ययान्तस्य च अन्तोदात्तता भवति। तत्र युगपद् ग्रहणमन्तरेण विरोधाभावात् यौगपद्ये सिद्धे पुनः युगपद् ग्रहणं यत् कृतं वर्तते तेन सिद्ध्यति यत् अन्यत्र यौगपद्येन तत्र स्वरविधानं न भवति। भवतु नाम यौगपद्येन न भवतु, किन्तु पर्यायता तु भवितुमर्हति। पर्यायस्तर्हि प्राप्नोति। तदा उच्यते पर्यायो रिक्तशासनात्। पर्यायविषयेऽपि न दोषः। कथं? यदयं रिक्ते विभाषा इति सिद्धे पर्याये पर्यायं शास्ति तद्याप्यति आचार्यः न पर्यायः भवति इति। रिक्ते विभाषे इत्यनेन पर्याय तत्र सिद्धे यत् पर्यायम् अत्र पर्यायं शास्ति पर्याय विषये तद्याप्यति आचार्यः यत्र स्वर विषये पर्यायोऽपि न भवति। अत्र रिक्ते विभाषा इति सूत्र विषये अत्र कैयटः प्रतिपादयति।
यद् रिक्ते विभाषा इति सूत्रं करोति किम्? तो रिक्ते विभाषा इति सूत्रं तावत् आद्युदात्तं करोति। रिक्ते विभाषा इति सूत्रम् आद्युदात्तं करोति। तत्र हि यः सूत्रमस्ति तत् कथयति यत् रिक्त शब्दे विकल्पेन आदिः उदात्तः भवति। अत्र रिक्त शब्दे आदिः उदात्तः भवति। अनन्तरं तत्र निष्ठा च द्व्यजनात् इति सूत्रेण अत्र निमात् आद्युदात्तं यत् प्राप्तं तत्र पूर्वपितृच्छेदेन भवति। अत्र एवं रूपेण अत्र स्थितिः एतस्य वर्तते। तत्र रिक्ते विभाषा इति सूत्रेण यद् आद्युदात्तता विधीयते विकल्पेन विधीयते। विभाषा इति उक्तमेव वर्तते। पक्षे तु अन्तोदात्तं भवति प्रत्ययस्वरेण। तेन रिक्त शब्दः एकदा आद्युदात्तः रिक्ते विभाषा इति सूत्रेण उदात्त विधाने, पक्षे च अत्र प्रत्ययस्वरेण अन्तोदात्तः भवति। तो अत्र पर्याये पर्यायं शास्ति तद्ज्ञापति आचार्य। यतोहि अत्र विभाषा ग्रहणं स्यात् तर्हि पर्यायत्वेन अत्र विधानमेव न स्यात्, प्रत्ययस्वरेण अन्तोदात्तता एव स्यात् इत्यर्थः। किन्तु अत्र किं करोति भाष्यकारः सूत्रकारः? रिक्ते विभाषा इति सूत्रेण रिक्त शब्दम् आद्युदात्तं शास्ति विकल्पेन। तेन पक्षे अत्र प्रत्ययस्वरेण अन्तोदात्तता भवति। तो एवं पर्याय युगपद्य पर्यायस्यापि निराशा संजाता है। युगपत् इति ग्रहणेन युगपत् स्वरः न प्रवर्तते इति ज्ञाप्यते। तबयुचान्तस्य युगपत् इत्यत्र रिक्ते विभाषात्र विभाषा ग्रहणेन यत् पर्यायेन स्वर विधानं वर्तते तद् विषयेपि अत्र ज्ञाप्यते आचार्यः यत् पर्यायेण तत्र स्वर विधानं न भवति इति। एवं रूपेण एतस्य विचारः अत्र कृतः वर्तते। तदेवं पर्याययोगस्य निराशे परत्व नित्यत्वाद युक्तः स्वरः अत्र भविष्यति। यः परः भवति नित्यः भवति स स्वरः भवति। फलतः स्वयमेव एकस्यैव स्वरस्य स्थितिः स्यात्। पुनः अत्र एतत् सूत्रं यत् कृतं वर्तते तस्य सूत्रस्य आवश्यकता नास्ति। नार्थः सूत्रेण अर्थात् अनुदात्तः पदमेकवर्णम् इति सूत्रस्य अनुदात्तं पदमेकवर्णम् इति सूत्रस्य आवश्यकतैव नास्ति। निष्प्रयोजनम् एतत् सूत्रम् इति अधुना यावत् यः विचारः तेन सिद्ध्यति। भाष्यकारः कथयति उदात्ते ज्ञापकं त्वेतत्। एतत् उदात्ते ज्ञापकं भवति। यत्र उदात्ते कृते ज्ञापकं भवति यत् अयमेव स्वरः भवतु, अन्ये ये अचः सन्ति तेषां तत्र भिन्नः स्वरः भवतु इति एव रूपेण तत्र ज्ञापनं करोति। केवलम् अत्र उदात्तस्यैव अत्र संग्रहः न भवति। अत्र वार्तिककारः कथयति स्वरितेन समाविशेत्। स्वरितेन समावेशः प्राप्नोति। अर्थात् यत्र पदे उदात्तो वा विहितः स्वरितो वा विहितः तम एकम उदात्तं स्वरितं वा स्वरं वर्जयित्वा अन्ये ये अचः सन्ति ते अनुदात्तः भवन्ति। एतदर्थम् एतत् सूत्रं वर्तते। तस्मान्नार्थः अनेन योगेन स्वरितेन समावेशः प्रसरि स्वरितेऽपि उदात्तः भवति। अतः एतस्य सूत्रस्य आवश्यकता नास्ति। अर्थात् एतदपि वार्तिकं तस्य खण्डनमेव विदधाति। अपि च
चेत् एतस्य सूत्रस्य आरम्भः क्रियते तदापि कश्चन दोषः इति विषये विचारः प्रवर्तते। अत्र एतद्विषये आरभ्यमाणेऽपि एतस्मिन् योगे अनेके दोषाः भवन्ति इति तात्पर्यम्। अग्रे दोषाः दत्ताः सन्ति, किन्तु तेषां दोषाणां विवेचनात् पूर्वम् अत्र कैयट ग्रन्थोऽपि विचारणीयः वर्तते। तो कैयट अतीव विचार्य वदति, रभसा न वदति इत्यर्थः। सः कथयति ज्ञापकात् अस्पष्टा संदिग्धा वा प्रतिपत्तिर्भवति। ज्ञापकात् अस्पष्टा अर्थात स्पष्टा प्रतिपत्तिः अर्थात ज्ञानं न भवति, संदिग्धा वा यः अस्पष्टा अथवा संदिग्धा अत्र प्रतिपत्तिर्नाम ज्ञानं भवति। साक्षात् विधाने तो स्पष्टा च असंदिग्धा अर्थात अत्र ज्ञापकात् एकः उदात्तः भवति, तद्भिन्नाः ये तत्र अचः सन्ति ते अनुदात्ताः भवन्ति, स्वयमेव सूत्रस्य आवश्यकता नास्ति इति ज्ञापनेन एवं न सिद्ध्यति यत् सर्वे अचः अनुदात्ताः भवन्ति वा न वा भवन्ति। पर्यायेण भवतु नार्हति, एकः एव स्यात्, तर्हि एकः आदिः अपि यः उदात्तः पूर्वं कृतः वर्तते स भवेत्, अथवा परः वा भवेत् अपरो वा भवेत्। अत्र कश्चन निश्चयात्मिका तत्र निश्चयात्मकः विचारः नास्ति, संदिग्धः तत्र विचारः वर्तते, अस्पष्टः वर्तते। यदा साक्षात् केनापि सूत्रेण वयं विधानं कुर्मः तर्हि निश्चयः भवति एतदेव विधानम् अत्र अनिवार्यं वर्तते, एवं रूपेण तत्र कार्यं जायते। तर्हि अत्र किं करणीयम्? अत्र यदा एव अयं योगः आरभ्यते तदा आरभ्यमाणे दोषप्रसङ्गः अनेके दोषाः अत्र उद्भाविताः सन्ति। इदमेव अनुदात्तस्य विधायकं लक्षणम् इति मत्वा दोषोपन्यासः। अर्थात् एतत् सूत्रमेव अनुदात्तस्य विधायकं वर्तते इति मत्वा अत्र दोषाणाम् अत्र स्थितिः जायते। एकम् अचं वर्जित्वा शिष्टानाम् अचाम् अनेन अनुदात्तत्वं क्रियते, तत्र येषाम् अचाम उदात्तत्वं स्वरितत्वं वा साक्षात् न विधीयते ते अस्य अवकाशः इति येषां शास्त्रेण उदात्तं स्वरितत्वं विधीयते तच्च येषां न निवर्तयेत् तेषां निवृत्तिं नैव कर्तुं शक्नोति। कथं? यथा आमलकीजः इत्यत्र चतुर्णाम् उदात्तत्वं शास्त्रेण विधीयते। आमलकीजः इति कथम्? अत्र आमलकी इत्यत्र ङीष् प्रत्ययः, ङीष् प्रत्ययः प्रत्ययस्वरेण उदात्तः भवति, प्रत्ययादुदात्तः इति सूत्रमेव वर्तते। अत्र गतिकारको पदात् कृत इति सूत्रेण कृतस्वरः अत्र भवति। तो कृतस्वरत्वेन अत्र ज घटकः यः अकारः सः उदात्तः भवति। एवमेव दीर्घकाशतुसभ्राष्ट घटं जे इति सूत्रेण पूर्वपदं यद्वर्तते आमलक इति तत्र आद्युदात्तः भवति। एवं अन्त्यात् पूर्वं वफचः इति सूत्रेण अत्र लकार आमलकी इत्यत्र ल घटकः अकारः उदात्तः भवति। अत्र विरोधाभावः। युगपत् उदात्त चतुष्टयस्य प्राप्तिः वर्तते। अत्र किं करणीयम्? यदा कस्यचित् एकः एव उदात्तः गृह्यते तर्हि शिष्टाः ये सन्ति स्वराः ते अनुदात्ताः स्युः। एकवर्जम् इत्यस्मात् हि अत्र वचनात् यस्य उदात्त स्वरित विधानं स वर्ज्यते इति विप्रतिषेधात् अनुपपत्तिः अत्र कथ्यते। अन्तश्च तवैयुगपत् इत्यादि सूत्रेषु पूर्वोक्तेन प्रकारेण द्वौ अपि अत्र वर्ज्यते। उदात्तावनुदात्तस्य स्वरितः इत्यनेन स्वरितत्वं न भवति। नोदात्त स्वरितोदय मगारकाशगालवानाम् इति पक्षे तस्य प्रतिषेधः स्यात्। तो एवं अनेके दोषाः अत्र दत्ताः वर्तन्ते।
तद्विषये अत्र वार्तिककारः कथयति अनुदात्ते प्रतिषेधानुपत्तिरेकस्मिन् युगपत् सम्भवात्। किं तात्पर्यम् एतस्य? अनुदात्ते प्रतिषेधो न उपपद्यते। यदा अनुदात्त विधानं भवति अनुदात्त विषये प्रतिषेधः अत्र सम्पन्नः न भवति। पठिष्यति अत्र आचार्यः विप्रतिषेधम् इति सूत्रे जे दीर्घाद् वह्वचः। तो जे दीर्घाद् वह्वचः, जे विषये तत्र दीर्घात् वह्वचः भवति इति सप्रतिषेधः न उपपद्यते। अत्र जे दीर्घो व्यचः इति अत्र विषये अस्माभिः विचारणीयः अयं विषयः। तत्र जे दीर्घाद् वह्वचः इति पश्यामस्तावत् एतत् सूत्रम्। एतद् वार्तिकं वर्तते, न खलु सूत्रम्। एतद्विषये अग्रे तत्र विचारः भविष्यति, तत्रैव अधिकं विचारं वयं कुर्मः। अत्र केवलं यत् यादृशम् अत्र विवेचनं भाष्यकारस्य वर्तते तद्दृष्ट्या विचारयामः। तो जे दीर्घाद् वह्वचः अर्थात् अत्र जे विषये अत्र दीर्घात् अत्र वह्वचः अत्र ग्रह्यते तस्य कार्यं भवति। स विप्रतिषेधः न उपपद्यते। अत्र विप्रतिषेधः तस्य उपपत्तिः न भवितुमर्हति। किं कारणं? तत्र कारणमस्ति एकस्मिन् युगपत् सम्भवात्। एकस्मिन् एककालावच्छेदेन कार्यस्य सम्भवः दृश्यते। कथम्? असति खलु सम्भवे विप्रतिषेधो भवति। यत्र उभयोः कार्ययोः तत्र प्रतिपत्तिः कालावच्छेदेन न भवितुमर्हति, तत्र विप्रतिषेधः भवति। अन्यत्र लब्धावकाशो एकस्मिन् युगपत् प्रवृत्तिः तुल्यबल विरोधः। एकस्यैव कार्यस्य उत्पत्तिः करणीया भवति यत्र तद्विषये तत्र विप्रतिषेधः भवति। अस्ति च सम्भवः यद् उभयं स्यात्। अत्र सम्भवः अस्ति, एकः उदात्तः वा भवतु, अन्यः अनुदात्तो वा भवतु, स्वरितो वा भवतु। कथं सम्भवः? भवान् कथयति यत् अस्ति च सम्भवः यद् उभयं प्राप्नोति। कथं सम्भवः भवितुमर्हति? यदा अनुदात्तं पदम् एकं वर्जितम् इत्युच्यते तत् इह नास्ति। अत्र एकं वर्जयित्वा पदम् अनुदात्तं भवति इति यदा एतत् न स्वीक्रियते तदा इह नास्ति। किं कारणं? न अनेन उदात्तत्वं प्रतिषिध्यते। अनेन अनुदात्तं पदमेक वर्जम् इति सूत्रेण उदात्तस्य निषेधः न क्रियते। किं क्रियते? अनुदात्तत्वम् अनेन क्रियते। अनुदात्तस्य विधानं करोति, न तु उदात्तस्य निषेधं विदधाति। अस्ति च सम्भवः यत् उभयोः उदात्तत्वं स्यात्। तौ उभौ उदात्तौ वर्जयित्वा शेषः अनुदात्तः स्यात्। अस्ति च सम्भवः यद् उभयोश्च उदात्तत्वं स्यात्, अन्येषां च अनुदात्तत्वं स्यात्। अत्र विषये कैयटः विचारयति यत् यदि नोदात्तं पदमेक वर्जम् इति सूत्रस्य स्वरूपं स्यात् तदा तु एवं वक्तुं शक्यते। उदात्तस्य प्रतिषेधः भवति तदा दोषः न स्यात्। एकम् अचं वर्जयित्वा सर्वेषाम् अनुदात्तत्वस्य निषेधात् उदात्तत्वस्य निषेधनात्। क्वचित् पाठः न अनेन उदात्तत्वं क्रियते। तस्य किं तात्पर्यं स्यात्? भाष्यग्रन्थस्य
तत्र अयमर्थः स्यात् यदि उदात्तं पदमेकम् इति सूत्रं कृत्वा उदात्तम् एकम् एव पदे भवति इति नियमाय उदात्तं क्रियते तदा न स्यात् दोषः इत्यपि समाधानं किञ्चित् अत्र प्रस्तुतं कैयटेन। एतद् विषये अग्रे भाष्यकारः कथयति यदि पुनः अयम् अधिकारः विज्ञायते किं कृतं भवति अधिकारः प्रतियोगं तस्य अनिर्देशार्थे इति योगे योगे उपतिष्ठते। अर्थात अनुदात्तं पदमेकवर्जम् इति सूत्रं परिभाषा सूत्रं मास्तु अधिकार सूत्रं भवति। तेन किं स्यात् एतत् सूत्रं प्रतियोगम् उपतिष्ठेत। यथा अत्र किमपि सूत्रं वर्तते तत्सूत्रम् अत्र उदात्तत्वं विदधाति तत्र एतत् सूत्रम् उपतिष्ठते। यथा चिता इति सूत्रं वर्तते चिता इति सूत्रम् अन्तोदात्तं विदधाति। पुनः अत्र सूत्रमायाति अनुदात्तं पदमेकवर्जम् चितासु इति सूत्रेण विहितः यः उदात्तः तमेकं वर्जयित्वा शेषाः अचः अनुदात्तः भवन्ति इति तस्य स्वरूपं स्यात्। तदा किं भवेत् तदा उच्यते जे दीर्घान्तस्य आदिः उदात्तः भवति। तत्र जे दीर्घान्तस्य आदिः उदात्तः भवति उपस्थितम् इदं भवति अनुदात्तं पदमेकवर्जम् अर्थात् जे दीर्घान्तस्य आदिः उदात्तः भवति अनन्तरम् इदं सूत्रम् उपस्थितं भवति अनुदात्तं पदमेकवर्जम् एवं अन्त्यात् पूर्वं बहुवचः इति सूत्रम् उपस्थितं भवति तत्र अनुदात्तं पदमेकवर्जम् इति सूत्रं भवति। अत्र पूर्वेण अस्तु वर्ज्यमानता परेण वा इति परेण भविष्यति परत्वात् तथा परत्वात् तस्य स्वरस्य विधानम् अत्र भवितुमर्हति। अत्र अधिकार विषये दोषं दर्शयति भाष्यकारः। सः कथयति नैवं शक्यम् एवमपि साष्ठिक एव स्वरः संगृहीतः स्यात् ये अन्ये सप्ताध्याय्यां स्वरास्ते न संगृहीताः स्युः समानोदरे शयित चोदात्तः अस्ति दधि सत्यक्षणामनुदात्तः एतेषां संग्रहः न स्यात्। केवलं षष्ठाध्याये स्वराः कथिताः वर्तन्ते सूत्राणि तत्र उपदिष्टानि सन्ति तेषां ग्रहणं तु भवितुमर्हति किन्तु ये चतुर्थाध्याये सन्ति यथा समानोदरे शयित ओचोदात्तः अत्र चतुर्थाध्याये से इदं सूत्रम् अस्ति दधि सत्यक्षणामनुदात्तः इति सप्तमाध्याये से एतत् सूत्रम् एतेषां ग्रहणं न भवितुमर्हति। तदा उच्यते अत्र सिद्धं भवितुमर्हति। सिद्धं त्वेकाननुदात्तत्वात् सिद्धमेतत् कथं सिद्धम् एकाननुदात्तत्वात् अनुदात्तं पदमेकवर्जम् इस सूत्रस्य अत्र न्यासः एव भिन्नः स्यात्। एकाननुदात्तत्वात् एकस्य अनुदात्तत्वात् एकः तत्र अनुदात्तः भवति एकाननुदात्तं भवति इति वक्तव्यम्। प्रश्नः भवति किमिदम् एकानुदात्तत्वं किमिदम् एकानुदात्तत्वात् अत्र यत् एकाननुदात्तत्वात् इति भवता उक्तं तत्र किमिदम् तत्र अननुदात्तत्व विषये अत्र व्याख्यानं वदति भाष्यकारः। अत्र न उदात्तः इति अनुदात्तः न अनुदात्तः इति अननुदात्तः इति तात्पर्यम् अननुदात्तः इत्यस्य भवति। अर्थात् एकः अननुदात्तः अस्मिन् तद् इदम् एकाननुदात्तम्
इति तत्र बहुव्रीहि समासः। एकः स्वरः यत्र अननुदात्तः अर्थात् अनुदात्त भिन्नः अर्थात् स्वरितो वा भवति उदात्तो वा भवति तद्विषये एवं विचारः वर्तते। तो अननुदात्तः तत्र इत्यद्विषये एकम् अननुदात्तं यस्मिन् असौ एकाननुदात्तत्वात् अनया सिद्ध्यते। भवतूनां सिद्धिस्तु भवतुमर्हेत् प्रयोगाणां किन्तु तत्रापि एकः दोषः आयाति। कस्य दोषः? सूत्रं तर्हि भिद्यते। अत्र सूत्रभेदस्य प्रसङ्गः। अत्र कैयटः कथयति सिद्धं त्विति प्रतीकमादाय एकाननुदात्तं पदम् इति परिभाषायाः स्वरूपं स्यात् तदा यस्याचः स्वरः विधीयते स एव अविद्यमानः उदात्तः न भवति। शिष्टस्तु अविद्यमानोदात्तः इति उदात्त निषेधः संपद्यते। यत्र च एकस्य स्वरः विधीयते तत्र इदम् उपतिष्ठते इति उभयोः अस्य उपस्थाने अत्र विप्रतिषेधोपपत्तिः भवितुमर्हति इति धिया अत्र उक्तमस्ति। तर्हि किं करणीयम् एतद्विषये इति प्रश्नः आयाति। भाष्यकारः कथयति यत्र पाणिनेः यः न्यासः सः नोल्लङ्घनीयः यतो हि अतीव विचार्य पूर्वकाण्येव सूत्राणि रचितानि सन्ति। अतएव भाष्यकारः कथयति यथा न्यासमेव अस्तु अर्थात् अनुदात्तं पदमेकव्रजं यत् सूत्रस्य स्वरूपं भगवता पाणिनिना उपदिष्टं तदेव स्वरूपमस्तु। प्रश्नः भवति तद्विषये तु भवता अनेक दोषाः उपस्थापिताः वर्तन्ते। ननु चोक्तम् अनुदाते विषेधानुपत्तिः एकस्मिन् युगपत् संभवात् उच्यते नैष दोषः। अत्र दोषः न भवति। कथमिति? यतो हि एतत् सूत्रं परिभाषा सूत्रं वर्तते, परिभाषेयं। तर्हि किं स्यात् परिभाषेयं वर्तते? तत्र कार्यं भवति परिभाषा विषये संज्ञा विषये पक्षद्वयं। कार्यकालपक्षः यथोद्देशपक्षः। तत्र यतो हि एतत् परिभाषा सूत्रम् अत्र कार्यकालं संज्ञा परिभाषं यत्र कार्यं तत्रोपस्थितम् इदं द्रष्टव्यम्। यत्र यथोद्देशपक्षेण कार्यं सिद्धं भवति तत्र यथोद्देशपक्षः स्वीकरणीयः। यत्र कार्यकालपक्षेण उद्देश्यस्य सिद्धिर्भवति तत्र कार्यकालपक्षः स्वीकरणीयः। अत्र अस्माभिः कार्यकालपक्षः स्वीक्रियते। यत्र कार्यं तत्रोपस्थितम् इदं द्रष्टव्यम्। जे दीर्घान्तस्य आदिः उदात्तः भवति। जे विषये दीर्घान्तस्य आदिः उदात्तः भवति तत्र उपस्थितम् इदं भवति अनुदात्तं पदमेकवचनम्। अन्त्यात् पूर्वं बहुवचनः उपस्थितम् इदं भवति अनुदात्तं पदमेकवचनम्। तत्र यस्य बहुवचनः अन्त्यात् पूर्वम् उदात्तं भवति तम् एकं वर्जयित्वा शिष्टम् अनुदात्तं भवति। तत्र पूर्वेण अस्तु वर्ज्यमानता परेण वा परेण भविष्यति परत्वात्। परेण कार्यम् अत्र भविष्यति। कथं भविष्यति? परत्वात्। अतएव पूर्वोक्तः परत्वात् नित्यत्व च कार्यं भवति, स्वरादिकं कार्यं भवति इत्यर्थः। अथवा नेदं पारिभाषिकानुदात्तस्य ग्रहणम्। अत्र पारिभाषिकं यत् अनुदात्तम् उच्चैर तत्र नीचैरनुदात्तः इति सूत्रेण विहितं यत् अनुदात्तत्वं तस्य ग्रहणमत्र न क्रियते। तर्हि कस्य ग्रहणं क्रियते? अनुदात्तत्वेन तु तस्यै प्रसिद्धिः वर्तते यस्य ज्ञानम् अस्माभिः नीचैरनुदात्तः इति सूत्रेण क्रियते। तर्हि कथं भवान् कथयति पारिभाषिकस्य अनुदात्तस्य ग्रहणमत्र न भवति? उच्यते अन्वर्थो ग्रहणम्। अर्थात अनुदात्त शब्दस्य यः अर्थः सः अर्थः संघटते यत्र तस्य ग्रहणमित्यर्थः।
कश्चार्थः अन्वर्थः तस्य अविद्यमानम् उदात्तम् इति अनुदात्तम् इति विग्रह तस्य भवति। अविद्यमानम् उदात्तम् इति अनुदात्तम् एवं एतस्य स्वरूपम् अस्माभिः क्रियते। एतद् विषये अत्र कैयटः कथयति परिभाषेयम् इति भाष्यग्रन्थम् आदाय प्रतीकरूपेण न्यासान्तरे यदि परिभाषात्वम् आश्रियते तदा यथा न्यासेऽपि न दोषः फले विशेषाभावात् स्वर विधिलिंगा चेयम परिभाषा अर्थात स्वर विधिलिंगा स्वर विधि लिंगम चिन्हम प्रवर्तकम यस्याः सा स्वर विधिलिंगा अर्थात स्वरम दृष्ट्वा यस्य तत्र प्रवृत्तिर्भवति। लिंगम नाम हेतुः अत्र हेतुः अपि लिंगपदेन उच्यते। तृतीयान्तं वा पंचम्यन्तं वा लिंगवचनं हेतुः इति न्यायिकेषु प्रसिद्धं वर्तते। लिंगशब्देन हेतोः ग्रहणं भवति। अतएव अत्र उक्तं वर्तते स्वरविधिलिंगा चेयं परिभाषा। एक शब्दः संख्यावाची नास्ति, संख्येयवाची वर्तते। अनुदात्तश्रुत्युपादानात् तद्विरोधी स्वरितः उदात्तश्च संख्येयः गृह्यते ततश्च उदात्त स्वरित विधौ अस्याः परिभाषाया उपस्थानात् द्वयोः लक्षणयोः अस्याः उपस्थाने विप्रतिषेधस्य अत्र सिद्धि भवितुमर्हति इति प्रतिपादितवान् अत्र कैयटः। अग्रे तावत् अथवेत्यादिनः पुनः विचारयति। सः कथयति न क्षमतां तत्र अथवा इति प्रतीकमादाय अथवा नेदं परिभाषा पारिभाषिकम् अनुदात्तस्य ग्रहणम् इति यत् भाष्यकारस्य कथनं वर्तते यत् अत्र अनुदात्त शब्दः अत्र पारिभाषिका न गृह्यते अपितु अन्वर्थ गृह्यते। तद्विषयेपि कैयटस्य चिन्तनं वर्तते। लक्षणम् इदम् उदात्तत्व प्रतिषेधार्थम् इदं यत् लक्षणं पारिभाषिकं नास्ति अन्वर्थम् अन्वर्थस्य ग्रहणं वर्तते इति विषये यद् उच्यते तत् लक्षणम् इदम् उदात्तत्व प्रतिषेधार्थं वर्तते। एकवर्जम् इत्यनेन तु प्रतिषेध पर्युदासः क्रियते। लक्षणद्वयस्य एकस्मिन् पदे सन्निपाते को वर्ज्यताम् यदा उभयोः प्राप्तिर्भवति तदा इत्युत्पद्यते तद्विषये तत्र विप्रतिषेधः भवति। अर्थात् अत्र एवं भूतं किञ्चित् पदं यत्र उदात्त स्वरूपी वर्तते स्वरित स्वरूपी वर्तते उभयोः स्थितिः वर्तते। तयोः कश्चित् एकः एव स्वरः वर्जितः स्यात् अन्ये स्वरे तत्र अनुदात्तत्व विधानमेव स्यात्। फलतः तत्र विप्रतिषेधः भवति। तेन परत्वात् परः यः स्वरः सः शिष्यते अन्ये ये स्वराः सन्ति ते अनुदात्ताः भवन्ति इति तात्पर्यं वर्तते। स्वरितेऽपि उदात्तोऽस्ति इति तस्यापि प्रतिषेधेन अनेन प्रतिषेधः अनेन विधीयते इत्येवं प्रतिपादितम्। अग्रे तावत् वार्तिककारः तद्विषये आक्षिपति। एकवर्जमिति च अप्रसिद्धिः संदेहात्। एकवर्जम् इत्यस्यापि तत्र अप्रसिद्धिः भवति। कथम् अप्रसिद्धिः भवति इति प्रश्नः पुनः जागर्ति। तत्र अप्रसिद्धेः कारणं किं जायते तत्रोच्यते तस्य कारणं भवति संदेहात्। संदेहात् अत्र अप्रसिद्धिः भवति एकवर्जमित्यस्य। कथं संदेहः भवति न ज्ञायते कः एका वर्जितव्यः अर्थात् उदात्तो वा वर्जितव्यः स्वरितो वा वर्जितव्यः अर्थात् अत्र परनित्यन्तराङ्गत्वेन सर्वत्र व्यवस्था अत्र स्वीकृता न भवति।
तद्विषयेपि एवं स्वरूपं तत्र आगन्तुमर्हति। तो इमां समस्यां समाधातुम् अत्र पुनः वार्तिककारः अग्रे वदति सिद्धं तु यस्मिन्ननुदात्त उदात्त वचनानर्थक्यं तद्वर्ज्यम्। अर्थात यस्मिन् अनुदात्ते उदात्त वचनानर्थक्यम्, यस्मिन् अनुदात्ते उदात्त वचनम अनर्थकं स्यात् स एकः उदात्तः अत्र वर्जनीयः। तात्पर्यं किं वर्तते? अनवकाशः स्वरः वर्ज्यते इति तात्पर्यम् एतस्य वर्तते। प्रदीपकारः तथा कथितवान्। अत्रापि कश्चन विचारः उपस्थितः भवति। यथा एकम् उदाहरणम् एवं भूतं वर्तते यत्र प्रत्ययस्वरस्यापि प्राप्तिः वर्तते, प्रकृतिस्वरस्यापि प्राप्तिः वर्तते। प्रकृतिप्रत्यययोः स्वरस्य सावकाशत्वात् अप्रसिद्धिः। यदा प्रकृतिस्वरस्य प्रत्ययस्वरस्य उभयोः प्राप्तिः वर्तते, उभयोः सावकाशता वर्तते, उभयोः सावकाशत्वात् अत्र अप्रसिद्धिः स्यात्। वो अत्र विप्रतिषेधः स्यात्। कथं कुत्र अयं दोषः? यदा प्रकृतिस्वरस्य अवकाशः भवति यत्र अनुदात्तः प्रत्ययः तत्र प्रकृतिस्वरः स्वयमेव अवशिष्यते। कथं भूतम् एतत् उदाहरणं वर्तते? तद्वर्तते तथा पचति पठति इत्यत्र। कथम् अत्र प्रकृतिस्वरः शिष्टः भवति? पश्यतु तावत्। पठति इत्यत्र पठ धातुः धातुस्वरेण उदात्तः भवति। तिप् प्रत्ययः शप् प्रत्ययः एतौ उभौ अपि प्रत्ययौ पितौ वर्तेते, अर्थात पित पकारित संज्ञकौ। तेन अनुदात्तं सुपितौ इति सूत्रेण स्वयमेव अनुदात्तो भवतः। तदा अनुदात्तं पदमेकवरजम् इत्यस्य प्राप्तिरेव नास्ति। तत्र स्वयमेव उदात्तता प्रकृतिस्वरस्य सिद्ध्यति पचति पठति इत्यत्र। एवं प्रत्ययस्वरस्यापि अवकाशः वर्तते। कुत्र? यत्र अनुदात्ता प्रकृतिः वर्तते। कथम अनुदात्ता प्रकृति कुत्र वर्तते? यथा समत्वं सिमत्वं, सेम सम सिम इति। सम इति सिम इति सर्वनाम संज्ञकम् इति पदद्वयम्। अत्र त्वत्व समसिमेत्यनुच्चानि इति सूत्रं वर्तते। एतत् सूत्रं तावत् फिट् सूत्रमस्ति। त्वत् त्व समसिम एते सर्वनाम संज्ञकाः शब्दाः अनुदात्ताः भवन्ति। अत्र प्रकृतिः सम इत्यत्र सिम इत्यत्र सम इत्यत्र स घटकः अकारः म घटकः अकारः, सिम इत्यत्र सि घटकः इकारः म घटकः अकारः। एते सर्वेपि अनुदात्ताः भवन्ति अनेन सूत्रेण त्वत्व समसिमेत्यनुच्चानि इति सूत्रेण। यथा पूर्वमस्माभिः उक्तम् एतत् फिट् सूत्रं वर्तते। अत्र त्व प्रत्ययः भवति तस्य भावस्तु तलो इत्यनेन। त्व घटकः यः अकारः सः प्रत्ययस्वरेण उदात्तः भवति। तो एवं रीत्या अत्र प्रत्ययस्वरः चरितार्थः वर्तते। कर्तव्यं तैत्तिरीयः। कर्तव्यम् इत्यत्र क्री धातुः धातुस्वरेण उदात्तः भवति। तव्य इति प्रत्ययः अत्र प्रत्ययस्वरेण अद्युदात्तः वर्तते। तत्र क्री घटकस्य ऋकारस्यापि उदात्तता वर्तते,
तव्य इत्यत्र त घटकस्य अकारस्यापि उदात्तता वर्तते प्रत्ययस्वरणे प्रत्ययाद्युदात्तः इति नियमात् धातुविषयेण धातोः अन्तः उदात्तः भवति अत्र एकः एव स्वरः क्रि घटकः ऋकारः इति स उदात्तः भवति एवं रीत्या अत्र उदात्तत्वद्वयम् तर्हि अत्र प्रकृतिस्वरः अत्र शिष्टस्वरः स्यात् आहुषित प्रकृतिस्वरः शिष्टः स्यात् प्रकृतिस्वरः अथवा प्रत्ययस्वरः इति विप्रतिषेधः अत्र भवति एवं तैत्तिरीयः इत्यत्र तित्तिरि इति शब्दः तस्मात् छ प्रत्ययः तित्तिरि शब्दः प्रातिपदिकत्वात् अन्तोदात्तः भवति फिषोन्तोदात्तः इति सूत्रेण फिष इति नाम प्राचीनानां प्रातिपदिक इत्यस्य पर्यायत्वं वर्तते तो फिषः अन्तः उदात्तः भवति अर्थात् प्रातिपदिकस्य अन्तः उदात्तः भवति इति रीत्या अत्र तित्तिर शब्दः अन्तोदात्तः वर्तते अथ च यः छ प्रत्ययः अत्र वर्तते सः छ प्रत्ययः अत्र उदात्तः भवति प्रत्ययस्वरेण तेन तैत्तिरी इति शब्देपि उभयोः प्राप्तिः वर्तते कस्य अत्र स्वरूपं स्यात् अत्र तित्तिरि इति शब्दः क्षम्यतां तत्र एकम् अपरं सूत्रं वर्तते शकुनीनां च लघुपूर्वम् तो शकुनीनां च लघुपूर्वम् इति सूत्रेण तित्तिरि इति शब्दे द्वितीय ति घटकः इकारः उदात्तः भवति मध्योदात्तस्य विधानं वर्तते अत्र मध्योदात्तता भवति अनेन तत्र फिट् सूत्रेण तो इत्थम् अत्र पूर्व विप्रतिषेधः प्राप्नोति तर्हि समाधानं कथं स्यात् उच्यते अतः अत्र अप्रसिद्धिः भवति प्रकृति प्रत्ययो स्वरस्य अवकाशत्वात् तत्र अप्रसिद्धिः स्वरविधानस्य तदा एतद् विषये उच्यते विप्रतिषेधात् प्रत्ययस्वरः विप्रतिषेधात् विप्रतिषेधे परं कार्यम् इति रीत्या अत्र परः स्वरः कः भवति प्रत्ययस्वरः यतो हि प्रकृतिः पूर्वं भवति अनन्तरं प्रत्ययः भवति तो यः अनन्तरं स्वरः भवति स एव परः भवति इति कृत्वा परत्वात् तत् प्रत्ययस्वरः भवति विप्रतिषेधात् प्रत्ययस्वरो भविष्यति तदा उच्यते एतदपि समाधानम् उचितं कथमिति नैवं विप्रतिषेधे परम् इत्युच्यते न परः प्रत्ययस्वरः अत्र प्रत्ययस्वरः परः नास्ति अर्थात् प्रत्ययविधायकं यत् शास्त्रं तत् परशास्त्रं नास्ति तदपेक्षया तर्हि कथं तस्य परत्वेन तस्य विधानमत्र भवितुमर्हेत् तदा उच्यते विप्रतिषेधे परं कार्यं यत्र परशब्दः उपदेशस्थानम् आदाय तस्य परत्वं न गृह्यते तर्हि किं गृह्यते परिति शब्दः इष्टवाची यस्य विधानेन इष्टस्य सिद्धिः भवति स एव परः तस्य प्राबल्यं भवति तस्य परस्य इष्टस्य कार्यस्य फलतः तत्कार्यं तत्र प्रवर्तते इष्टवाची परशब्दः विप्रतिषेधे परम् अर्थात् यद् इष्टं तद् भवति इत्यर्थः तो एवं रूपेण भूयान् विचारः वर्तते अग्रेपि एतस्य सूत्रस्य विषये विचाराः सन्ति तद्विषये वयं तत्र श्वः विचारं कर्ता स्मः अद्य अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।